नमः। अथ द्वितीयोऽध्यायः। संजय उवाच, तं तथा कृपया विष्टं शूपूर्णकुले क्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदन। श्रीभगवानुवाच, कुतस्ता कष्मदमिदं विषमे समुपस्थितम्? अनार्यजुत्समस्वर्यमकीर्तिकरमर्जुन क्लैव्यं मामस्मगमापार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच, कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन। गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपि हलोके। हत्वा च कामान्स्तु गुरूनिहैव गुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्युत्पः कतरन्नो गरीयो यत्त्वा जये यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामत्येव स्थितः प्रमुखे धातराष्ट्रः। कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः। यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। नहि प्रपश्यामि ममापरित्यागच्छोषणमिन्द्रियाणाम्। अवाप्य भूभावसपत्नं वृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच, एवमुक्त्वा ऋषिकेश गुडाकेशः परन्तप। न युद्ध इति गोविन्दमुक्त्वा तूष्णीं बभूव। तमुवाच ऋषिकेशः प्रहसन्निव भारत, सेनयोर्वयोर्पत्य विषीदन्तमिदं वचः। श्रीभगवानुवाच, अशोचानन्वशोचस्तं प्रज्ञवादांश्च भाषते। गतासूनगतासूचनानुशोचन्ति पण्डितः। न त्वेवाहं जातु नासं नत्तं नेमे जनाधिपः। न चैव न भविष्याम सर्वे वयमतः परं। देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जर। तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शात्तु कौन्तेय शीतोष्णसुखदुःखदः। आगमापायिनो नित्यास्तांस्थितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दुष्टोन्दस्तनयोस्तत्त्वदर्शिभिः। अविनाशितु तत्त्वि येन सर्वमिदं ततं। विनाशमव्ययस्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देह नित्यस्योक्ता शरीरिणः। अनाशिनो प्रमेयस्य तस्माद्युद्धस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौतौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदचिन्नायं भूत्वा भविता वा न भूयः। अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं न एनं वयमव्ययम्।
यावानर्थो दर्पाणि सर्वतः संपुतोदके
ते संगुष्ट कर्मणि योगस्थ कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्ध सिद्धो समो भूत्व समत्वं योग उच्यते दुरेणाह्य वरं कर्म बुद्धियोगार्थनञ्जय बुद्धौ शरणमन्विच्य कृपणं फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युच्यस्तु योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बन्ध विनिर्मुक्त पदं गच्छन्तनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाति यदा स्थास्यसि निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितजेः किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा काम सर्वान् पार्थ मनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्वनुद्विग्नमानः सुखेषु विगतस्पृहः वितरागभया क्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानपि स्नेहस्तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न तेष्टितस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गाणिव सर्वशः इन्द्रियाणिन्द्रियातेजस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषु पजायते संगात् संजायते काम कामात् क्रोधो विजायते क्रोधात्थवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मप्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां विचरतं यन्मनोऽनुविधीयते तदस्य हरति प्रज्ञ वायोर्नाभमिवाम्बसि तस्मान्त्यस्य महाबाहो निगृहीष्टानि सर्वशः इन्द्रियाणिन्द्रियार्थेन तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यं जागर्ति संयमि यस्यं जागर्ति भूतानि सानिशा पश्यतो मुने आपूर्यमानमचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वं पुंश्चरति निःस्पृहः निर्मलो निरहङ्कार स शान्तिमधिगच्छति एष
उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः।